हासो हासः कविकुलगुरु कालिदासो विलासः इति वचनं ध्यायं ध्यायं नाट्यमञ्चनं जायते तत्र प्रहसनं तु विशेषायते। रूपकभेदेषु तावत् हास्यरसपरिपूरिते प्रहसने उपहासः परिहासः विडम्बनामात्रं व्यङ्ग्यं च प्रतिपदं प्रस्तूयन्ते। यद्यपि जिह्वानुसारिणः षड्रसाः साधारणसृष्ट्याम् इति कः न जानीते, परं भावभूम्यनुगुणं भावानुकृतिपरस्य नाट्यस्य अनुगुणं तु न्यूनातिन्यूनं नवरसाः सर्वतः एव स्वीकृताः। यत्र रसराजस्य शृङ्गारस्य अधिकोपकारकत्वं भजते हास्यरसः, अथ एतद्धि हास्यं कुतः इति जिज्ञास्यते सति प्रहसनं हास्यरसप्रधानं भवति। हास्यं कस्मात् भवति? भरतेन उक्तं शृङ्गाराद्धि भवेद् हास्यः, किन्तु तत्र अनौचित्यम् अपेक्षितम्। लोकदृष्ट्या शास्त्रदृष्ट्या यत्र क्वचित् अनौचित्यं भवति तदा हासः भवति। प्रसंगे अनौचित्य प्रवृत्ति मात्रे परिनिष्ठितं भवति एतद् हास्यम् इति न, प्रत्युत विदूषकादीनां विविधपात्राणां यदपि भवति कृत्य जातं तद् वस्तुतः अनेकलक्ष्यान्वितम् अपि शक्यते अनुभवितुम्। सत्यपि एवं किमर्थं हि एतस्मै हासाय हास्याय वा दीयते प्राधान्यम्, अथ च कथमिव मानवजीवनं तद्गतस्वास्थ्यं वा सुप्रभावयते चित्तप्रसादकं हि हास्यं, तदा आप्यते उत्तरमेवम्। यदा वयं हसामः तदा अस्माकं शरीरं एंडोर्फिन् इति शरीरस्य प्राकृतिकं फील गुड रसायनं मुञ्चति, येन आरामस्य सन्तुष्टेः च भावः प्रवर्धयति। यस्मिन् काले मानसिक स्वास्थ्य विकाराः वर्धन्ते, हास्यं मानसिक स्वास्थ्य रोगेषु सकारात्मकं सहायं कर्तुं शक्नोति। वस्तुतः हासस्य हास्यरसस्य किं वा एतद्रसान्वितानाम् अनेकविधग्रन्थानां च शास्त्रीयं लौकिकं हि समीक्षणं विभाव्येत चेत् तदा अन्योक्तिद्वारा कूटोक्तिद्वारा च येषां केषामपि कुत्सिताचाराणां रोधमात्रलक्ष्यस्य हास्यतत्त्वस्य माहात्म्यम् अधिकमेव विशदितं जायते नाम। उपसरामि सुन्दरीं परिहरामि वेदनाम्, उपसरामि सुन्दरीं परिहरामि वेदनाम्, भूलोकमेनकामा स्पृशामि सत्वरम्। समग्रतः हास्यरस प्राधान्यं हास्यदिवस समायोजनादिभिः न एषु दिवसेषु एव प्रदीयमानम्, अपितु समाजदर्पणभूते साहित्ये, तत्रापि विशिष्टे संस्कृतेः साहित्ये सैद्धान्तिकैः लौकिकैः च आचारप्रचारादिभिः चेतः प्रसादकं हास्यम् अवाप्यते सुहास्यस्वरूपे। नारायणदत्तमिश्र विहितं वार्तावलिवृत्तं DD न्यूज़।